सावधान, अभी जो आप सुनने जा रहे हैं वह स्तोत्र ब्रह्मवैवर्त पुराण का प्रचंड सिद्धि प्रदायक स्तोत्र है, जो स्वयं धर्म के मुख से निकला है। पूर्ण सुनने का समय हो तभी आगे सुने। जय श्री राधा कृष्ण। इस स्तोत्र के अंत में वर्णन है, श्री कृष्ण के यह 24 नाम धर्म के मुख से प्रकट हुए हैं। जो मनुष्य प्रातःकाल उठकर इनका पाठ करता है वह सुखी रहता है और सर्वत्र विजयी होता है। मृत्यु के समय यदि कोई श्री हरि का स्मरण करता है तो उसे निश्चित ही सिद्धि प्राप्त होती है। अंत समय में वह हरि के धाम को प्राप्त करता है और सदा के लिए हरि का सेवक बन जाता है। ऐसे व्यक्ति से धर्म सदा जुड़ जाता है, उसका अधर्म में कभी आकर्षण नहीं होता। उसके हाथ में चारों पुरुषार्थ धर्म, अर्थ, काम और मोक्ष स्थिर हो जाते हैं। जो कोई उस भक्त को देख लेता है उसके सारे पाप भय से भाग जाते हैं। भय और दुख भी उसी प्रकार दूर हो जाते हैं जैसे गरुड़ के आने पर सर्प भाग जाते हैं। ऐसे गुप्त और रहस्यमय स्तोत्र स्तुतियां हम आपके लिए लेकर आते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य कीजिएगा, वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में जय श्री राधे कृष्ण कमेंट करना न भूलें। ऐसे रहस्यमय स्तोत्र अपने संबंधी जनों से शेयर अवश्य करें। आइए सुनते हैं धर्मकृतम श्री कृष्ण स्तुतिः। ॐ अथ धर्मकृतं श्रीकृष्णस्तोत्रम्। श्रीधर्म उवाच। कृष्णं विष्णुं वासुदेवं परमात्मानमीश्वरं गोविन्दं परमानन्दमेकमक्षरमच्युतं गोपेश्वरं च गोपीशं गोपं गोरक्षकं विभुं गवामीशं च गोष्ठस्थं गोवत्सपुच्छधारिणं गोगोपगोपिमध्यस्थं प्रधानं पुरुषोत्तमं वन्दे नवद्यमनघं श्यामं शान्तं मनोहरम् इत्युच्चार्य समुत्तिष्ठन् रत्नसिंहासने वरे ब्रह्मविष्णुमहेशांस्तान् सम्भाष्य स उवासः। 24 नामानि धर्मवक्रोद्गतानि च यः पठेत् प्रातरुत्थाय स सुखी सर्वतो जयी। मृत्युकाले हरेर्नाम तस्य साध्यं लभेद्ध्रुवम् स यात्यन्ते हरेः स्थानं हरिदास्यं भवेद्ध्रुवम्। नित्यं धर्मस्तं घटते नाधर्मे तद्रतिर्भवेत्। चतुर्वर्गफलं तस्य शश्वत्करगतं भवेत्। तं दृष्ट्वा सर्वपापानि पलायन्ते भयेन च भयानि चैव दुःखानि वैनतेयमिवोरगाः। श्रीधर्म उवाच। कृष्णं विष्णुं वासुदेवं परमात्मानमीश्वरं गोविन्दं परमानन्दमेकमक्षरमच्युतं गोपेश्वरं च गोपीशं गोपं गोरक्षकं विभुं गवामीशं च गोष्ठस्थं गोवत्सपुच्छधारिणं गोगोपगोपिमध्यस्थं प्रधानं पुरुषोत्तमं वन्दे नवद्यमनघं श्यामं शान्तं मनोहरम् इत्युच्चार्य समुत्तिष्ठन् रत्नसिंहासने वरे ब्रह्मविष्णुमहेशांस्तान् सम्भाष्य स उवासः। 24 नामानि धर्मवक्रोद्गतानि च यः पठेत् प्रातरुत्थाय स सुखी सर्वतो जयी। मृत्युकाले हरेर्नाम तस्य साध्यं लभेद्ध्रुवम् स यात्यन्ते हरेः स्थानं हरिदास्यं भवेद्ध्रुवम्। नित्यं धर्मस्तं घटते नाधर्मे तद्रतिर्भवेत्। चतुर्वर्गफलं तस्य शश्वत्करगतं भवेत्। तं दृष्ट्वा सर्वपापानि पलायन्ते भयेन च भयानि चैव दुःखानि वैनतेयमिवोरगाः। श्रीधर्म उवाच। कृष्णं विष्णुं वासुदेवं परमात्मानमीश्वरं गोविन्दं परमानन्दमेकमक्षरमच्युतं गोपेश्वरं च गोपीशं गोपं गोरक्षकं विभुं गवामीशं च गोष्ठस्थं गोवत्सपुच्छधारिणं गोगोपगोपिमध्यस्थं प्रधानं पुरुषोत्तमं वन्दे नवद्यमनघं श्यामं शान्तं मनोहरम् इत्युच्चार्य समुत्तिष्ठन् रत्नसिंहासने वरे। ब्रह्मविष्णुमहेशांस्तान् सम्भाष्य स उवासः। 24 नामानि धर्मवक्रोद्गतानि च यः पठेत् प्रातरुत्थाय स सुखी सर्वतो जयी। मृत्युकाले हरेर्नाम तस्य साध्यं लभेद्ध्रुवम् स यात्यन्ते हरेः स्थानं हरिदास्यं भवेद्ध्रुवम्। नित्यं धर्मस्तं घटते नाधर्मे तद्रतिर्भवेत्। चतुर्वर्गफलं तस्य शश्वत्करगतं भवेत्। तं दृष्ट्वा सर्वपापानि पलायन्ते भयेन च भयानि चैव दुःखानि वैनतेयमिवोरगाः। श्रीधर्म उवाच। कृष्णं विष्णुं वासुदेवं परमात्मानमीश्वरं गोविन्दं परमानन्दमेकमक्षरमच्युतं गोपेश्वरं च गोपीशं गोपं गोरक्षकं विभुं गवामीशं च गोष्ठस्थं गोवत्सपुच्छधारिणं गोगोपगोपिमध्यस्थं प्रधानं पुरुषोत्तमं वन्दे नवद्यमनघं श्यामं शान्तं मनोहरम्। इत्युच्चार्य समुत्तिष्ठन् रत्नसिंहासने वरे ब्रह्मविष्णुमहेशांस्तान् सम्भाष्य स उवासः। 24 नामानि धर्मवक्रोद्गतानि च यः पठेत् प्रातरुत्थाय स सुखी सर्वतो जयी। मृत्युकाले हरेर्नाम तस्य साध्यं लभेद्ध्रुवम् स यात्यन्ते हरेः स्थानं हरिदास्यं भवेद्ध्रुवम्। नित्यं धर्मस्तं घटते नाधर्मे तद्रतिर्भवेत्। चतुर्वर्गफलं तस्य शश्वत्करगतं भवेत्। तं दृष्ट्वा सर्वपापानि पलायन्ते भयेन च भयानि चैव दुःखानि वैनतेयमिवोरगाः। श्रीधर्म उवाच। कृष्णं विष्णुं वासुदेवं परमात्मानमीश्वरं गोविन्दं परमानन्दमेकमक्षरमच्युतं गोपेश्वरं च गोपीशं गोपं गोरक्षकं विभुं गवामीशं च गोष्ठस्थं गोवत्सपुच्छधारिणं गोगोपगोपिमध्यस्थं प्रधानं पुरुषोत्तमं वन्दे नवद्यमनघं श्यामं शान्तं मनोहरम्। इत्युच्चार्य समुत्तिष्ठन् रत्नसिंहासने वरे ब्रह्मविष्णुमहेशांस्तान् सम्भाष्य स उवासः। 24 नामानि धर्मवक्रोद्गतानि च यः पठेत् प्रातरुत्थाय स सुखी सर्वतो जयी। मृत्युकाले हरेर्नाम तस्य साध्यं लभेद्ध्रुवम् स यात्यन्ते हरेः स्थानं हरिदास्यं भवेद्ध्रुवम्। नित्यं धर्मस्तं घटते नाधर्मे तद्रतिर्भवेत्। चतुर्वर्गफलं तस्य शश्वत्करगतं भवेत्। तं दृष्ट्वा सर्वपापानि पलायन्ते भयेन च भयानि चैव दुःखानि वैनतेयमिवोरगाः। ॐ धर्मकृतं श्रीकृष्णस्तोत्रम्।